कर्तव्येन प्रजा भूता वै सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्त्वयं तु सुनितानि चिक्रीतवसने कुले जलेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करीं पुष्टिं पितरां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेव महावः आर्द्रां यत्करणीं यत्तिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेव महावः महावः लक्ष्मीमनपगामिनीं यस्यां हिरण्यं निर्भूतं गावो दास्योऽस्माभिन्देयं पुरुषानहं यस्तु जप्रयतो भूत्वा दुर्यादाज्यमन्नम् प्रियः पञ्चदशश्चन्द्र श्रीकामस्तदं जपेत् आनन्दकर्तमश्चैव चिक्रीतैः विश्रुताः अरयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मानने पद्मपूरू पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी